हरये नमः। एकादशस्कन्धः। अथ प्रथमोऽध्यायः। श्रीबादरायणिरुवाच कृत्वा दैत्यवधं कृष्णः स रामः यदुभिः वृतः भुवः अवतारयत् भारं जविष्टं जनयन् कलिं एकोपिताः सुबहुपाण्डुसुताः सपत्नैः दुर्द्यूतहेलन कचग्रहणादिभिः तान् कृत्वा निमित्तं इतरतः समेतान् हत्वा नृपान् निरहरत् क्षितिभारम् ईशः भूभारराजप्रतना यदुभिः निरस्य गुप्तैः स्वबाहुभिः अचिन्तयत् अप्रमेयः मन्ये अवनेः ननु गतः अपि अगतं हि भारं यद्यादमं कुलम् अहो अविशक्यम् आस्ते न एव अत्यन्त परिभवः अस्य भवेत् कथञ्चित् मत्संश्रयस्य विभव उन्नहनस्य नित्यम् अन्तःकलिं यदुकुलस्य विदाय वेणुस्तम्भस्य वह्निमिव शान्तिम् उपैमिदाम। एवं व्यवसितः राजन् सत्यसङ्कल्पः ईश्वरः शापव्याजेन विप्राणां सञ्जह्रे स्वकुलं विभुः स्वमूर्त्या लोकलावण्य निर्मुक्त्या लोचनं नृणां गीर्भिः ताः स्मरतां चित्तं पदैः तान् ईक्षतां क्रियाः आच्छिद्य कीर्तिं सुश्लोकां वितत्य हि अञ्जसा कौ तमो अनया तरिष्यन्ति इति अगात् स्वं पदम् ईश्वरः। राजोवाच ब्रह्मण्यानां वदान्यानां नित्यं वृद्ध उपसेविनां विप्रशापः कथम् अभूत् वृष्णीनां कृष्णचेतसां यन्निमित्तः स वै शापः यादृशः द्विजसत्तमः कथं एकात्मनां वेद एतत् सर्वं वदस्व मे। श्रीशुक उवाच बिभ्रद्वपुः सकलसुन्दरसन्निवेशं कर्म आचरन् भुवि सुमङ्गलम् आप्तकामः आस्थाय दामरममाणः उदारकीर्तिः संहर्तुमैच्छत कुलं स्थितकृत्यशेषः कर्माणि पुण्यनिवहानि सुमङ्गलानि गायज्जगत् कलिमल अपहराणि कृत्वा कालात्मना निवसता यदुदेवगेः पिण्डारकं सम् अगमन् मुनयौ निसृष्टाः विश्वामित्रः असितः कण्वः दुर्वासा भृगुरङ्गिराः कश्यपः वामदेवः अत्रि वसिष्ठः नारदादयः क्रीडन्तः तान् उपव्रज्य कुमाराः यदुनन्दनाः उपसङ्गृह्य पप्रच्छुः अविनीताः ते वेशयित्वा स्त्रीवेषैः साम्बं जाम्बवती सुतं येषा पृच्छति वः विप्राः अन्तर्वर्तिनी असितेक्षणा प्रष्टुं विलज्जति साक्षात् प्रब्रूत अमोघदर्शनाः प्रसोष्यन्ति पुत्रकामा किं स्वित् सञ्जनयिष्यति। एवं प्रलब्धा मुनयः तान् ऊचुः कुपिताः नृप जनयिष्यति वः मन्दाः मुसलं कुलनाशनं तच्छ्रुत्वा ते अति संत्रस्ताः विमुच्य सहसा उदरं साम्बस्य ददृशुः तस्मिन् मुसलं खलु अयस्मयं किं कृतं मन्दभाग्यैः नः किं वदिष्यन्ति नः जनाः इति विह्वलिताः गेहान् आदाय मुसलं ययुः तच्च उपनीय सदसि परिम्लान मुखश्रियः राज्ञे आवेदयान् चक्रुः सर्वयादवसन्निधौ श्रुत्वा अमोघं विप्रशापं दृष्ट्वा च मुसलं नृप विस्मिताः भयसन्त्रस्ताः बभूवुः द्वारका ओकसः तच्चूर्णयित्वा मुसलं यदुराजः स आहुकः समुद्रसलिले प्रास्यत् लोहं च अस्य अवशेषितं कश्चित् मत्स्यः अग्रसीत् लोहं चूर्णानि तरलैः ततः उह्यमानानि वेलायां लग्नानि आसन् किल एरकाः मत्स्यः गृहीतः मत्स्यग्नैः जालेन अन्यैः सह अर्णवे तस्य उदरगतं लोहं स शल्ये लुब्धकः अकरोत् भगवान् ज्ञातसर्वार्थः ईश्वरः अपि तद् अन्यथा कर्तुं न ऐच्छत् विप्रशापं कालरूपी अन्वमोदत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे प्रथमोऽध्यायः। श्रीहरये नमः।
अथ द्वितीयोऽध्यायः। श्रीशुक उवाच गोविन्दभुजगुप्तायां द्वारवत्यां कुरुद्वः अवात्सीत् नारदः अभीक्ष्णं कृष्ण उपासनलालसः को नु राजन् इन्द्रियवान् मुकुन्दचरणाम्बुजं न भजेत सर्वतो मृत्युः उपास्यम् अमरोत्तमैः तम् एकदा तु देवर्षिं वसुदेवः गृह आगतम् अर्चितं सुखम् आसीनम् अभिवाद्य इदमब्रवीत्। वसुदेव उवाच भगवान् भवतः यात्रा स्वस्तये सर्वदेहिनां कृपणानां तथा पित्रोः उत्तमश्लोकवर्त्मनां भूतानां देवचरितं दुःखाय च सुखाय एव हि साधूनां त्वादृशाम् अच्युत आत्मनां भजन्ति ये यथा देवाः अपि तथैव तान् छाया इव कर्मसचिवाः साधवः दीनवत्सलाः ब्रह्मन् तथापि पृच्छामः धर्मान् भागवतांस्तव यान् श्रुत्वा श्रद्धया मर्त्यः मुच्यते सर्वतो भयात् अहं किल पुरा अनन्तं प्रजार्थः भुवि मुक्तिदम् अपूजयं च न मोक्षाय मोहितः देवमायया यथा विचित्रव्यसनात् भवद्भिः विश्वतो भयात् मुच्येम हि अञ्जसा एव अद्धा तथा नः शादी सुव्रत। श्रीशुक उवाच राजन् एवं कृतप्रश्नः वसुदेवेन धीमता प्रीतः तम् आह देवर्षिः हरेः संस्मारितः गुणैः। नारद उवाच सम्यक् एतद् व्यवसितं भवता सात्वत ऋषभ यत् पृच्छसे भागवतान् धर्मान् त्वं विश्वभावनान् श्रुतः अनुपडितः ध्यातः आदृतः वा अनुमोदितः सद्यः पुनाति सद्धर्मः देव विश्वद्रुहो अपि हि त्वया परमकल्याणः पुण्यश्रवणकीर्तनः स्मारितः भगवान् अद्य देवः नारायणः मम अत्रापि उदाहरन्तीम् इमम् इतिहासं पुरातनम् आर्षबाणां च संवादं विदेहस्य महात्मनः प्रियव्रतः नाम सुतः मनोः स्वायम्भुवस्य यः तस्य अग्निद्रः ततः नाभिः ऋषभः तत्सुतः स्मृतः तम् आहुः वासुदेव अंशं मोक्षधर्मविवक्षया अवतीर्णं सुतशतं तस्य आसीत् ब्रह्मपारगं तेषां वै भरतः ज्येष्ठः नारायणपरायणः विख्यातं वर्षमेतत् यन्नाम्ना भारतम् अद्भुतं स भुक्तभोगां त्यक्त्वा इमां निर्गतः तपसा हरिम् उपासीनः तत्पदवीं लेभे वै जन्मभिः त्रिभिः तेषां नवद्वीपपतयः अस्य समन्ततः कर्मतंत्र प्रणेतारः 180 द्विजातयः नव अभवन् महाभागाः मुनयः हि अर्थशंसिनः श्रमणाः वातरशनाः आत्मविद्या विशारदाः कविः हरिः अंतरिक्षः प्रबुद्धः पिप्पलायनः आविर्होत्र अथ द्रुमिलः चमसः करभाजनः ते एते भगवत् रूपं विश्वं सदसत् आत्मकम् आत्मनो अव्यतिरेकेण पश्यन्तः व्यचरन् महीम् अव्याहत इष्टगतयः सुरसिद्ध साध्य गन्धर्वयक्ष नर किन्नर नागलोकान् मुक्ताः चरन्ति मुनिचारण भूतनाथ विद्याधर द्विज गवां भुवनानि कामं ते एकदा निमेहे सत्रम् उपजग्मुः यदृच्छया वितायमानं ऋषिभिः अजनाभे महात्मनः तान् दृष्ट्वा सूर्यसङ्काशान् महाभागवतान् नृपः यजमानः अग्नयः विप्राः सर्वे एव उपतस्थिरे विदेहः तान् अभिप्रेत्य नारायणपरायणान् प्रीतः सम्पूजयांश्चक्रे आसनस्तान् यथा अर्हतः तान् रोचमानान् स्वरुचा ब्रह्मपुत्रोपमान् नव पप्रच्छ परमप्रीतः प्रश्रय अवनतः नृपः विदेह उवाच मन्ये भगवतः साक्षात् पार्षदान् वः मधुद्विषः विष्णोः भूतानि लोकानां पावनाय चरन्तिः दुर्लभः मानुषः देहः देहिनां क्षणभङ्गुरः तत्रापि दुर्लभं मन्ये वैकुण्ठप्रियदर्शनम् अथ आत्यन्तिकं क्षेमं पृच्छामः भवतः अनगाः संसारे अस्मिन् क्षणार्धो अपि सत्सङ्गः शेवदिः नृणां धर्मान् भागवतान् ब्रूत यदि नः श्रुतये क्षमं यैः प्रसन्न प्रपन्नाय
दास्यति आत्मानमपि अजः। श्रीनारद उवाच एवं ते निमिना पृष्टाः वसुदेव महत्तमाः प्रतिपूज्य अब्रुवन् प्रीत्या स सदस्यः ऋत्विजं नृपं। कविः उवाच मन्ये अकुतश्चिद्भयम् अच्युतस्य पादाम्बुज उपासनम् अत्र नित्यम् उद्विग्नबुद्धेः असद् आत्मभावात् विश्वात्मना यत्र निवर्तते बीः। ये वै भगवता प्रोक्ताः उपायाः हि आत्मलब्धये अञ्जः पुंसाम् अविदुषां विद्धि भागवतान् हितान् यानास्ताय नरः राजन् न प्रमाद्येत कर्हिचित् धावन् निमील्य वा नेत्रे न स्खलेत् न पतेत् इह कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा अनुसृतस्वभावात् करोति यत् सकलं परस्मै नारायणायेति समर्पयेत् तत्। भयं द्वितीय अभिनिवेशतः स्यात् ईशात् अपेतस्य विपर्ययः अस्मृतिः तान्मायया अतः बुधः आभजेत् तं भक्त्या एकया ईशं गुरुदेवता आत्मा अविद्यमानः अपि अवभाति हि द्वयः ध्यातुः धिया स्वप्नमनोरथौ यथा तत्कर्म संकल्पविकल्पकं मनः बुधः निरुन्ध्यात् अभयं ततः स्यात्। शृण्वन् सुभद्राणि रताङ्गपाणेः जन्मानि कर्माणि च यानि लोके गीतानि नामानि तदर्थकानि गायन् विलज्जः विचरेत असङ्गः एवं व्रतः स्वप्रियनामकीर्त्या जात अनुरागः द्रुतचित्त उच्चैः हसति अतः रोदिति रौति गायति उन्मादवत् नृत्यति लोकबाह्यः कं वायु अग्निं सलिलं महीं च ज्योतिंषि सत्त्वानि दिशः द्रुमादीन् सरित्समुद्रांश्च हरेः शरीरं यत्किञ्च भूतं प्रणमेत् अनन्यः भक्तिः परेश अनुभवः विरक्तिः अन्यत्र च एष त्रिक एककालः प्रपद्यमानस्य यदा अश्नतः स्युः तुष्टिः पुष्टिः क्षुद् अपायः अनुगासम् इति अच्युत अङ्घ्रिं भजतः अनुवृत्त्या भक्तिः विरक्तिः भगवत्प्रबोधः भवन्ति वै भागवतस्य राजन् ततः परां शान्तिम् उपैति साक्षात्। राजोवाच अथ भागवतं ब्रूत यद्धर्मः यादृशः नृणां यथाचरति यद्ब्रूते यैर्लिङ्गैः भगवत्प्रियः। हरिर्वाच सर्वभूतेषु यः पश्येत् भगवद्भावम् आत्मनः भूतानि भगवति आत्मनि एष भागवतोत्तमः। ईश्वरे तद् अधीनेषु बालिशेषु द्विषत्सु च प्रेम मैत्री कृपा उपेक्षा यः करोति स मध्यमः। अर्चायामेव हरये पूजां यः श्रद्धया ईहते न तद्भक्तेषु च अन्येषु स भक्तः प्राकृतः स्मृतः। गृहीत्वा अपि इन्द्रियैः अर्थान् यः न द्वेष्टि न हृष्यति विष्णोः मायां इदं पश्यन् स वै भागवतोत्तमः। देहेन्द्रियप्राणमनोधियां यः जन्म अप्यय क्षुद्भ्यः तर्षकृश्रैः संसारधर्मैः अविमुह्यमानः स्मृत्या हरेः भागवतप्रधानः। न कामकर्मबीजानां यस्य चेतसि सम्भवः वासुदेवे देव एकनिलयः स वै भागवतोत्तमः। न यस्य जन्मकर्मभ्यां न वर्णाश्रमजातिभिः सज्जते अस्मिन् अहम्भावः देहे वै स हरेः प्रियः। न यस्य स्वः पर इति वित्तेषु आत्मनि वाभिदा सर्वभूतसमशान्तः स वै भागवतोत्तमः। त्रिभुवनविभवहेतवे अपि अकुण्ठ स्मृतिः अजितात्मा सुरादिभिः विमृग्यात् न चलति भगवत्पदारविन्दात् लवनिमिष अर्धमपि यः स वैष्णव अग्रयः। भगवत उर्विक्रम अङ्घ्रिशाखा नखमणिचन्द्रिकया निरस्ततापे हृदि कथम् उपसीदतां पुनः सः प्रभवन्ति चन्द्र इव उदितेः अर्कतापः। विसृजति हृदयं न यस्य साक्षात् हरिः
अभिहितः अपि अगौगनाशः प्रणयरशनया धृत अङ्घ्रिपद्मः स भवति भागवतप्रधानः उक्तः इति श्रीमद्भागवते महापुराणे पारमहंससंहितायाम् 11 स्कन्धे 2योऽध्यायः। श्रीहरये नमः। अथ 3योऽध्यायः। राजोवाच परस्य विष्णोः ईशस्य मायिनामपि मोहिनीं मायां वेदितुमिच्छामः भगवन्तः ब्रुवन्तु नः न अनुतृप्ये जुषन् युष्मद् वचः हरिकथामृतं संसारतापनिस्तप्तः मर्त्यः तत्तापभेषजम् अन्तरिक्ष उवाच येभिः भूतानि भूतात्मा महाभूतैः महाभुज ससर्ज उच्च अवचानि आद्यः स्वमात्रा आत्मप्रसिद्धये एवं सृष्टानि भूतानि प्रविष्टः पञ्चधातुभिः एकदा दशदा आत्मानं विभजन् जुषतैर्गुणान् गुणैः गुणान् स भुञ्जानः आत्मप्रद्योतितैः प्रभुः मन्यमानः इदं सृष्टम् आत्मानम् इह सज्जते कर्माणि कर्मभिः कुर्वन् स निमित्तानि देहभृत् तत्तत्कर्मफलं गृह्णन् भ्रमति इह सुख इतरम् इत्थं कर्मगतिः गच्छन् बहु अभद्रवहाः पुमान् आभूतसम्प्लवात् सर्ग प्रलयौ अश्नुते अवशः धातु उपप्लव आसन्ने व्यक्तं द्रव्यगुणात्मकम् अनादिनिधनः कालः हि अव्यक्ताय अपकर्षति शतवर्षा हि अनावृष्टिः भविष्यति उल्बणा भुवि तत्काल उपचिता उष्ण अर्कः लोकान् स्त्रीन् प्रतपिष्यति पातालतलम् आरभ्य सङ्कर्षणमुख अनलः दहन् ऊर्ध्वशिखः विश्वक् वर्धते वायुना ईरितः सामर्तकः मेघगणाः वर्षति स्म शतं समाः दाराभिः हस्तिहस्ताभिः लीयते सलिले विराट् ततो विराजम् उत्सृज्य वैराजः पुरुषः नृप अव्यक्तं विशते सूक्ष्मं निरिन्दन इव अनलः वायुना कृतगन्धाभूः सलिलत्वाय कल्पते सलिलं तद्धृतरसं ज्योतिष्ट्वाय उपकल्पते हृतरूपं तु तमसा वायौ ज्योतिः प्रलीयते कृतस्पर्शः अवकाशेन वायुः नभसि लीयते कालात्मना हृतगुणं नभः आत्मनि लीयते इन्द्रियाणि मनोबुद्धि सह वैकारिकैः नृप प्रविशन्ति हि अहङ्कारं स्वगुणैः अहम् आत्मनि एष माया भगवतः सर्गस्थिति अन्तकारिणी त्रिवर्णावर्णिता अस्माभिः किं भूयः श्रोतुमिच्छसि राजा उवाच यथा एताम् ऐश्वरीं मायां दुस्तराम् अकृतात्मभिः तरन्ति अञ्जः स्थूलधियः महर्षे इदम् उच्यतां प्रबुद्ध उवाच कर्मणि आरभमाणानां दुःखहत्यै सुखाय च पश्येत् पाकविपर्यासं मिथुनीचारिणां नृणां नित्य आर्तिदेन वित्तेन दुर्लभेन आत्ममृत्युना गृह अपत्य आप्त पशुभिः का प्रीतिः साधितैः छलैः एवं लोकं परं विद्यात् नश्वरं कर्मनिर्मितं सतुल्य अतिशयध्वंसं यथा मण्डलवर्तिनां तस्मात् गुरुं प्रपद्येत जिज्ञासुः श्रेय उत्तमं शाब्दे परे च निष्णातं ब्रह्मणि उपशम आश्रयं तत्र भागवतान् धर्मान् शिक्षेद गुरु आत्मदैवतः अमायया अनुवृत्त्या यैः तुष्येत् आत्मा आत्मदः हरिः सर्वतः मनसः असङ्गम् आदौ सङ्गं च साधुषु दयां मैत्रीं प्रश्रयं च भूतेषु अद्धा यथा उचितं शौचं तपः तितिक्षां च मौनं स्वाध्यायम् आर्जवं ब्रह्मचर्यम् अहिंसां च समत्वं द्वन्द्वसंज्ञयोः सर्वत्र आत्मा ईश्वर आन्वीक्षीं कैवल्यम् अनिकेततां विविक्तचीरवसनं सन्तोषं येन केनचित् श्रद्धा भागवते शास्त्रे अनिन्दाम् अन्यत्र चापि हि मनोवाक्कर्मदण्डं च सत्यं शमदवौ अपि
श्रवणं कीर्तनं ध्यानं हरेः अद्भुतकर्मणः जन्म कर्म गुणानां च तदर्थे अखिलचेष्टितम् इष्टं दत्तं तपः जप्तं वृत्तं यच्च आत्मनः प्रियं दारान् सुतान् गृहान् प्राणान् यत् परस्मै निवेदनम् एवं कृष्णात्मनाथेषु मनुष्येषु च सौहृदं परिचर्यां च उभयत्र महत्सु नृषु साधुषु परस्पर अनुकथनं पावनं भगवत् यशः मितः रतिः मितः तुष्टिः निर्वृतिः मित आत्मनः स्मरन्तः स्मारयन्तश्च मितः अगओगहरं हरिं भक्त्या सञ्जातया भक्त्या बिभ्रति उत्पुलकां तनुं क्वचित् रुदति अच्युतचिन्तया क्वचित् हसन्ति नन्दन्ति वदन्ति अलौकिकाः नृत्यन्ति गायन्ति अनुशीलयन्ति अजं भवन्ति तूष्णीं परं एत्य निर्वृताः इति भागवतान् धर्मान् शिक्षन् भक्त्या तदुत्तया नारायणपरः मायाम् अञ्जः तरति दुस्तरां राजोवाच नारायण अभिधानस्य ब्रह्मणः परमात्मनः निष्ठाम् अर्हत नः वक्तुं यूयं हि ब्रह्म वित्तमाः पिप्पलायन उवाच स्थिति उद्भव प्रलयहेतुः अहेतुः अस्य यत्स्वप्नजागरसुषुप्तिषु सद्बहिश्च देह इन्द्रिय असुहृदयानि चरन्ति येन सञ्जीवितानि तदेव हि परं नरेन्द्र तदवेहि परं नरेन्द्र न एतत् मनो विशति वाग् उत चक्षुः आत्मा प्राण इन्द्रियाणि च यथा अनलम् अर्चिषः स्वाहा शब्दः अपि बोधकनिषेधतया आत्ममूलम् अर्थोक्तम् आह यदृते न निषेधसिद्धिः सत्वं रजस्तम इति त्रिवृदा एकमाधौ सूत्रं महान् अहमिति प्रवदन्ति जीवं ज्ञानक्रिया अर्थफलरूपतया उरुशक्तिः ब्रह्मैव भाति सदसच्च तयोः परं यत् न आत्मा जजान न मरिष्यति न येदते असौ न क्षीयते स्वनवित् व्यभिचारिणां हि सर्वत्र शश्वद अनपायि उपलब्धिमात्रम् प्राणः यथा इन्द्रियबलेन विकल्पितं सत् अण्डेषु पेशिषु तरुषु निश्चितेषु अण्डेषु पेशिषु तरुषु विनिश्चितेषु प्राणः हि जीवम् उपधावति तत्र तत्र सन्ने यत् इन्द्रियगणे अहमी च प्रसुप्ते कूटस्थ आशयं ऋते तद् अनुस्मृतिः नः यर्हि अब्जनाभचरण ऐषणया उरुभक्त्या चेतोमलानि विदमेत् गुणकर्मजानि तस्मिन् विशुद्धे उपलभ्यत आत्मतत्त्वं साक्षात् यथा अमलदृशोः सवितृप्रकाशः राजोवाच कर्मयोगं वदत नः पुरुषः येन संस्कृतः विधूय इह आशु कर्माणि नैष्कर्म्यं विन्दते परम् एवं प्रश्नं ऋषीन् पूर्वम् अपृच्छं पितुः अन्तिके न अब्रुवन् ब्रह्मणः पुत्राः तत्र कारणम् उच्यताम् आविर्होत्र उवाच कर्म अकर्म विकर्म इति वेदवादः न लौकिकः वेदस्य च ईश्वर आत्मत्वात् तत्र मुह्यन्ति सूरयः परोक्षवादः वेदो अयं बालानाम् अनुशासनं कर्म मोक्षाय कर्माणि विदत्ते हि अगदं यदा न आचरेत् यः तु वेदोक्तं स्वयम् अज्ञः अजितेन्द्रियः विकर्मणा हि अधर्मेण मृत्योः मृत्युम् उपैति सः वेदोक्तमेव कुर्वाणः निस्सङ्गः अर्पितमीश्वरे नैष्कर्म्यां लभते सिद्धिं रोचनार्थाः फलश्रुतिः यः आशु हृदयग्रन्थिं निर्जिहीर्षुः परमात्मनः विधिना उपचरेद्देवं तन्त्रोक्तेन च केशवं लब्ध अनुग्रहः आचार्यात् तेन सन्दर्शित आगमः महापुरुषम् अभ्यर्च्येत् मूर्त्या
अभिमतया आत्मनः शुचिः सम्मुखम् आसीनः प्राणसंयमनादिभिः पिण्डं विशोध्य संसन्यास कृतरक्षः अर्चयेत् हरिम् अर्चादौ हृदये चापि यथा लब्ध उपचारकैः द्रव्यक्षिति आत्मलिङ्गानि निष्पाद्य प्रोक्ष्य च आसनं पाद्यादीन् उपकल्प्य अथ सन्निधाप्य समाहितः हृदादिभिः कृतन्यासः मूलमन्त्रेण च अर्चयेत् स अङ्ग उपाङ्गं स पार्षदां तां मूर्तिं स्वमन्त्रतः पाद्य अर्घ्य अर्चन आचमनीय आद्यैः स्नानवासविभूषणैः गन्धमाल्या अक्षतस्रग्भिः धूपदीप उपहारकैः स अङ्गं सम्पूज्य विधिवत् स्तवैः स्तुत्वा नमेत् हरिम् आत्मानं तन्मयं ध्यायन् मूर्तिं सम्पूजयेत् हरेः शेषामादाय शिरसि स्वदाम्नि उद्वास्य सत्कृतम् एवम् अग्नि अर्क तोयादौ अतिथौ हृदये च यः यजति ईश्वरम् आत्मानम् अचिरात् मुच्यते हि सः इति श्रीमद्भागवते महापुराणे पारमहंस संहितायाम् 11 स्कन्धे 3योऽध्यायः। श्रीहरये नमः। अथ 4थोऽध्यायः। राजोवाच यानि यानि कर्माणि यैः स्वच्छन्दजन्मभिः चक्रे करोति कर्ता वा हरिः तानि ब्रुवन्तु नः। द्रुमिल उवाच यो वा अनन्तस्य गुणान् अनन्तान् अनुक्रमिष्यन् स तु बालबुद्धिः रजांसि भूमेः गणयेत कथञ्चित् कालेन न एव अखिलशक्तिदाम्नः भूतैः यदा पञ्चभिः आत्मसृष्टैः पुरं विराजं विरचय्य तस्मिन् स्व अंशेन विष्टः पुरुष अभिधानम् अवाप्य नारायण आदिदेवः यत्काय एष भुवनत्रयसन्निवेशः यस्य इन्द्रियैः तनुभृताम् उभय इन्द्रियाणि ज्ञानं स्वतः श्वसनतः बलम् ओज ईहा सत्त्वादिभिः स्थितिलय उद्भव आदिकर्ता आदौ अभूत् शतधृति रजसा अस्य सर्गे विष्णुः स्थितौ क्रतुपतिः द्विजधर्मसेतुः रुद्रः अप्ययाय तमसा पुरुषः स आद्यः इति उद्भवस्थितिलयाः सततं प्रजासु धर्मस्य दुहितरि अजनिष्ठमूर्त्यां नारायणः नर ऋषिप्रवरः प्रशान्तः नैष्कर्म्यलक्षणमुवाच चचार कर्म यो अद्यापि च आस्ते ऋषिवर्य निषेवित अङ्घ्रिः इन्द्रः विशङ्ख्य मम धाम जिगृच्छति इति कामं न्ययुङ्क्तन् स गणं स बदरि उपाख्यं गत्वा अप्सरो गण वसन्त सुमन्दवातैः स्त्रीप्रेक्षण इषुभिः अविद्यत् अतत् महिज्ञः विज्ञाय शक्रक्रतुम् अक्रमम् आदिदेवः विज्ञाय शक्रकृतम् अक्रमम् आदिदेवः प्राह प्रहस्य गदविस्मय यजमानान् मा वैष्टभोः मदन मारुत देववद्वः गृणीतनः बलिम् अशून्यम् इमं कुरुद्वम् इत्थं ब्रुवति अभयदे नरदेवदेवाः सव्रीडनम्रशिरसः स गृणं तम् ऊचुः न एतद्विभो त्वयि परे अविकृते विचित्रम् स्व आरामधीर निकर आनतपादपद्मे त्वां सेवतां सुरकृताः बहवः अन्तरायाः स्ववोकः विलङ्घ्य परमं व्रजतां पदं ते न अन्यस्य बर्हिषि बलीन् ददतः स्वभागान् दत्ते पदं त्वम् अविता यदि विघ्नमूर्ध्नि क्षुत् त्रिट् त्रिकाल गुण मारुत जह्वय शैष्णयात् न अस्मान् अपार जलदीन् अतितीर्य केचित् क्रोधस्य यान्ति विफलस्य वशं पदे गोः मज्जन्ति दुश्चर तपश्च वृथा उत्सृजन्ति
इति प्रगृणतां तेषां स्त्रियः अत्यद्भुतदर्शनाः दर्शयामास शुश्रूषां सुअर्चिताः कुर्वतीः विभुः ते देव अनुचराः दृष्ट्वा स्त्रियः श्रीः इव रूपिणीः गन्धेन मुमुः तासां रूप औदार्य हतश्रियः तानाह देवदेवेशः प्रणतान् प्रहसन्निव आसाम् एकतमां वृन्द्वं सवर्णां स्वर्गभूषणाम् ओमिति आदेशम् आदाय नत्वा तं सुरवन्दिनः ऊर्वशीम् अप्सरः श्रेष्ठां पुरस्कृत्य दिवं ययुः इन्द्राय आनम्य सदसि शृण्वतां त्रिदिव ओकसाम् ऊचुः नारायणबलं शक्रः तत्र आस विस्मितः हंसस्वरूपी अवदत् अच्युत आत्मयोगं दत्तः कुमार ऋषभः भगवान् पितानः विष्णुः शिवाय जगतां कलया अवतीर्णः तेन आहृता मधुबिदा श्रुतयः हयास्ये गुप्तः अप्यये मनुः इला ओषधयश्च मात्स्ये क्रौडे हतः दिदिज उद्धरत अम्बसहक्ष्मां कौर्मे धृतः अद्रिः अमृत उन्मथने स्वपृष्ठे ग्राहात् प्रपन्नम् इव राजम् अमुञ्चत् आर्थं संस्तुवन्तः अब्धिपतितान् श्रमणान् ऋषींश्च शक्रं च वृत्रवदतः तमसि प्रविष्टं देवस्त्रियः असुरगृहे पिहिताः अनाथाः जग्ने असुरेन्द्रम् अभयाय सतां नृसिंहे देवासुरे युधि च दैत्यपतीन् सुर अर्थे हत्वा अन्तरेषु भुवनानि अददात् कलाभिः भूत्वा अथ वामन इमाम् अहरत् बले हेक्ष्मां याञ्छात् छलेन सम् अदात् अदितेः सुतेभ्यः निक्षत्रियाम् अकृतगां च त्रिसप्तकृत्वः रामः तु हैहयकुल अप्यय भार्गव अग्निः सो अब्धिं बबन्ध दशभक्त्रम् अहन् सलङ्कं सीतापतिः जयति लोकमलग्न कीर्तिः भूमेः बर अवतरणाय यदुषु अजन्मा जातः करिष्यति सुरैः अपि दुष्कराणि बाधैः विमोहयति यज्ञकृतः अतदर्हान् शूद्रान् कलौ क्षितिभुजः न्यहनिष्यत् अन्ते एवं विधानि कर्माणि जन्मानि च जगत्पतेः भूरीणि भूर्यशसः वर्णितानि महाभुज इति श्रीमद्भागवते महापुराणे पारमहंस्यां एकादशस्कन्धे चतुर्थोऽध्यायः। श्रीहरये नमः। अथ पंचमोऽध्यायः। राजोवाच भगवन्तं हरिं प्रायः न भजन्ति आत्मवित्तमाः तेषाम् अशान्तकामानां का निष्ठा अविजितात्मनां। चमस उवाच मुखबाहु ऊरु पादेभ्यः पुरुषस्य आश्रमैः सह चत्वारः जज्ञिरे वर्णाः गुणैः विप्रादयः पृथक् ये येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरं न भजन्ति अवजानन्ति स्थानात् भ्रष्टाः पतन्ति अधः दूरे हरिकथाः केचित् दूरे अच्युतकीर्तनाः स्त्रियः शूद्रादयः च एव ते अनुकम्प्याः भवादृशा विप्रः राजन्य वैश्यौ च हरेः प्राप्ताः पदान्तिकं श्रौतेन जन्मना अथापि मुह्यन्ति आम्नायवादिनः कर्मणि अकोविदाः स्तब्धाः मूर्खाः पण्डितमानिनः वदन्ति चाटुकान् मूढाः यया माध्व्या गिरा उत्सुकाः रजसाघोरसङ्कल्पाः कामुकाः अहिमन्यवः दाम्भिकाः मानिनः पापाः विकसन्ति अच्युतप्रियान् वदन्ति ते अन्योन्यम् उपासितस्त्रियः गृहेषु वैतुन्यपरेषु च आशिषः यजन्ति असृष्ट अन्नविदान् अदक्षिणम् वृत्यै परं घ्नन्ति पशून् अतद्विदः श्रिया विभूत्या अभिजनेन विद्यया त्यागेन रूपेण बलेन कर्मणा जातस्मयेन अन्धधियः सह ईश्वरान् सतः अवमन्यन्ति हरिप्रियान् कलाः सर्वेषु शश्वत्थनुभृत्सु अवस्थितं यथा कम् आत्मानम् अभीष्टम् ईश्वरं वेदोपगीतं च न शृण्वते अबुधाः मनोरथानां प्रवदन्ति वार्तया लोके व्यवाय आमिष
मद्यसेवा नित्याः तु जन्तोः न हि तत्र चोदना व्यवस्थितिः तेषु विवाहयज्ञसुराग्रहैः आसु निवृत्तिरिष्टा धनं च धर्म एकफलं यतः वै ज्ञानं स विज्ञानम् अनुप्रशान्तिः गृहेषु युज्यन्ति कलेवरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यं यद्घ्राणभक्षः विहितः सुरायाः तथा पशोः आलभनं न हिंसा एवं व्यवायः प्रजया न रथ्या इमं विशुद्धं न विदुः स्वधर्मं ये तु अनेवं विदः असन्तः स्तब्धाः सद अभिमानिनः पशून् दुह्यन्ति विस्रब्धाः प्रेत्य खादन्ति ते च तान् द्विषन्तः परकायेषु स्वात्मानं हरिमीश्वरं मृतकेश अनुबन्धे अस्मिन् बद्धस्नेहाः पतन्ति अधः ये कैवल्यम् असम्प्राप्ताः ये च अतीताः च मूढतां त्रैवर्गिकाः कि अच्छणिकाः आत्मानं घातयन्ति ते ये ते आत्महनः अशान्ताः अज्ञाने ज्ञानमानिनः सीदन्ति अकृतकृत्या वै कालध्वस्तमनोरथाः हित्वा अति आयासरचिताः ग्रह अपत्य सुहृश्रियः तमो विशन्ति अनिच्छन्तः वासुदेव पराङ्मुखाः राजोवाच कस्मिन् काले स भगवान् किं वर्णः कीदृशः नृभिः नाम्ना वाक्येन विधिना पूज्यते तद् इह उच्यताम् करभाजन उवाच कृतं त्रेता द्वापरं च कलिः इत्येषु केशवः नानावर्ण अभिधा आकारः नाना एव विधिना युज्यते कृते शुक्लः चतुर्बाहुः जटिलः वल्कलाम्बरः कृष्णाजिन उपवीत अच्छान् बिभ्रत् दण्डकमण्डलो मनुष्याः तु तदा शान्ताः निर्वैराः सुहृदः समाः यजन्ति तपसा देवं शमेन च दमेन च हंसं सुपर्णः वैकुण्ठः धर्मः योगेश्वरः अमलः ईश्वरः पुरुषः अव्यक्तः परमात्मा इति गीयते त्रेतायां रक्तवर्णः असौ चतुर्बाहुः त्रिमेकलः हिरण्यकेशः त्रय्यात्मा स्रक् श्रुवादि उपलक्षणः तं तदा मनुजा देवं सर्वदेवमयं हरिं यजन्ति विद्यया त्रय्या धर्मिष्ठाः ब्रह्मवादिनः विष्णुः यज्ञः प्रश्निगर्भः सर्वदेव उरुक्रमः वृषाकपिः जयन्तश्च उरुगाय इति ईर्यते द्वापरे भगवान् श्यामः पीतवासा निज आयुधः श्रीवत्सादिभिः अङ्कैश्च लक्षणैः उपलक्षितः तं तदा पुरुषं मर्त्याः महाराज उपलक्षणं यजन्ति वेदतन्त्राभ्यां परं जिज्ञासवः नृप नमस्ते वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय अनिरुद्धाय तुभ्यं भगवते नमः नारायणाय ऋषये पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः इति द्वापरे उर्वीश स्तुवन्ति जगदीश्वरं नानातन्त्रविधानेन कलौ अपि यथा शृणु कृष्णवर्णं त्विषा कृष्णं स अङ्ग उपाङ्ग अस्त्र पार्षदं यज्ञैः सङ्कीर्तनप्रायैः यजन्तीः सुमेधसः देयं सदा परिभवघ्नम् अभीष्टदोहं तीर्थास्पदं शिव विरिञ्चिनुतं शरण्यं भृत्य आर्तिहं प्रणतपाल भवाब्धिपोथं वन्दे महापुरुष ते चरणारविन्दं त्यक्त्वा सुदिस्त्यज सुर ईप्सित राज्यलक्ष्मी धर्मिष्ठ आर्यवचसा यद अगात् अरण्यं माया मृगं दयितया ईप्सितम् अन्वदावत् वन्दे महापुरुषते चरणारविन्दम् एवं युगानुरूपाभ्यां भगवान् युगवर्तिभिः मनुजैः युज्यते राजन् श्रेयसाम् ईश्वरः हरिः कलिं सभाजयन्ति आर्याः गुणज्ञाः सारभागिनः यत्र संकीर्तनेन एव सर्वः स्वार्थः अभिलभ्यते न हि अतः परमः लाभः देहिनां भ्राम्यताम् इह यतः विन्देत परमां शान्तिं नश्यति संसृतिः कृत आदिषु प्रजाः प्रराजन् कलौ इच्छन्ति सम्भवं कलौ खलु भविष्यन्ति नर नारायणपरायणाः क्वचित् क्वचित् महाराज द्रविडेषु च भूरिशः ताम्रपर्णीं नदीं यत्र कृतमालापयस्विनी कावेरी च महापुण्या प्रतीची च महानदी
ये पिबन्ति जलं तासां मनुजाः मनुजेश्वर प्रायः भक्ताः भगवती वासुदेवे अमलाशयाः देवर्षिभूत आप्त नृणां पितॄणां न किङ्करः न अयं ऋणी च राजन् सर्वात्मना यः शरणं शरण्यं गतः मुकुन्दं परिहृत्य कर्तं स्वपादमूलं भजतः प्रियस्य त्यक्त अन्यभावस्य हरिः प्रवेशः विकर्म यच्च उत्पतितं कथञ्चित् दुनोति सर्वं हृदि सन्निविष्टः नारद उवाच धर्मान् भागवता नित्यं श्रुत्वा अथ मिथिलेश्वरः जायन्ते यान् मुनीन् प्रीतः स उपाध्यायः हि अपूजयत् ततो अन्तर्दधिरे सिद्धाः सर्वलोकस्य पश्यतः राजा धर्मान् उपातिष्ठन् अवाप परमां गतिं त्वमपि एतान् महाभाग धर्मान् भागवतान् श्रुतान् आस्थितः श्रद्धया युक्तः निस्सङ्गः यास्यसे परं युवयोः खलु दम्पत्योः यशसा पूरितं जगत् पुत्रतामगमत् यद्वां भगवान् ईश्वरः हरिः दर्शन आलिङ्गन आलापैः शयन आसन भोजनैः आत्मा वां पावितः कृष्णे पुत्रस्नेहं प्रकुर्वतोः वैरेण यं नृपतयः शिशुपालपौण्ड्र शाल्वादयः गतिविलासविलोकन आद्यैः ध्यायन्तः आकृतदियः शयन आसनादौ तत्साम्यम् आपुः अनुरक्तधियां पुनः किम् मा अपत्यबुद्धिम् अकृताः कृष्णे सर्वात्मनि ईश्वरे माया मनुष्यभावेन गूढ ऐश्वर्य परे अव्यये भूभार असुरराजन्य हन्तवे गुप्तये सताम् अवतीर्णस्य निर्वृत्यै यशः लोकवितन्यते श्रीशुकोवाच ये च श्रुत्वा महाभागः वसुदेवः अतिविस्मितः देवकी च महाभागा जगतुः मोहमात्मनः इतिहासम् इमं पुण्यं धारयेत् यः समाहितः स विदूय इह शमलं ब्रह्मभूयाय कल्पते इति श्रीमद्भागवते महापुराणे पारमहंस संहितायाम् 11 स्कन्धे 5मोऽध्यायः। श्रीहरये नमः। अथ 6ओऽध्यायः। श्रीशुक उवाच अथ ब्रह्मा आत्मजैः देवैः प्रजेशैः आवृतः अभ्यगात् भवश्च भूतभव्य ईशः ययौ भूतगणैः वृतः इन्द्रः मरुद्भिः भगवानादित्याः वसवः अश्विनौ ऋभवः अङ्गिरसः रुद्राः विश्वे साध्याश्च देवताः गन्धर्व अप्सरसः नागाः सिद्धचारणगुह्यकाः ऋषयः पितरश्चैव स विद्याधर किन्नराः द्वारकामुपसञ्जग्मुः सर्वे कृष्णदिदृक्षवः वपुषा येन भगवान् नरलोकमनोरमः यशः विधेने लोकेषु सर्वलोकमल अपहं तस्यां विभ्राजमानायां समृद्धायां महर्ऋद्धिभिः व्यचक्षत वितृप्त अक्षाः कृष्णम् अद्भुतदर्शनं स्वर्ग उद्यान उपगैः माल्यैः चादयन्तः यदुत्तमं गीर्भिः चित्रपदार्थाभिः तुष्टुभुः जगदीश्वरं देवावूचुः नताः स्म तेनाथपदारविन्दं बुद्धि इन्द्रिय प्राणमनोवचोभिः यच्चिन्त्यते अन्तर्हृदि भावयुक्तैः मुमुक्षुभिः कर्ममय उरुपाशात् त्वं मायया त्रिगुणया आत्मनि दुर्विभाव्यं व्यक्तं सृजसि अवसि लुम्पसि तद्गुणस्थः न एतैः भवान् अजित कर्मभिः अज्यते वै यत्स्वे सुखे अव्यवहिते अभिरतः अनवद्यः शुद्धिः नृणां न तु तथा ईड्य दुराशयानां विद्या श्रुत अध्ययन दान तपक्रियाभिः सत्त्वात्मनां ऋषभ ते यशसि प्रवृद्ध सच्छ्रद्धया श्रवणसंवृतया यथा स्यात् नः तव अङ्घ्रिः अशुभ आशय धूमकेतुः क्षेमाययः मुनिभिः आर्द्रहृदा उह्यमानः यः सात्वतैः समविभूतये आत्मवद्भिः व्यूहे अर्चितः सवनशः स्वः अतिक्रमाय यः चिन्त्यते प्रयतपाणिभिः अध्वर अग्नौ त्रय्या निरुक्त विधिना
ईश हविः गृहीत्वा अध्यात्मयोग उत योगिभिः आत्ममायां जिज्ञासुभिः परमभागवतैः परिष्टः पर्युष्टया तव विभो वनमालया इयं संस्पर्धिनी भगवती प्रतिपत्निवत् श्रीः सुप्रीणतम् अमुया अर्हणम् आददत्नः भूयात् सदा अङ्घ्रिः अशुभ आशय धूमकेतुः केतुः त्रिविक्रमयुतः त्रिपतत्पताकः यस्ते भय अभयकरः असुरदेव चम्बः स्वर्गाय साधुषु कलेषु इतराय भूमन् पादः पुनातु भगवन् भजताम् अगम्नः न सीवोत गाव इव यस्य वशे भवन्ति ब्रह्मादयः तनुभृतः मितुः अर्ध्यमानाः कालस्य ये प्रकृतिपूरुषयोः परस्य शम्नः तनोतु चरणः पुरुषोत्तमस्य अस्य असि हेतुः उदयस्थितिसंयमाना अव्यक्तजीव महताम् अपि कलामाहुः सो अयं त्रिणाभिः अखिल अपचये प्रवृत्तः कालः गभीरस्य उत्तमपुरुषः त्वं त्वत्तः पुमान् समधिगम्य यया स्ववीर्यं दत्ते महान्तमिव गर्भम् अमोघवीर्यः सो अयं तया अनुगत आत्मन् आण्डकोशं हैमं ससर्ज बहिरावरणैः उपेतं तत्तस्तुषश्च जगतश्च भगवान् अधीशः यन्मायया उत्थ गुणविक्रियय उपनीतान् यन्माययोत्थ गुणविक्रियया उपनीतान् अर्थां जुषन्नपि हृषीकपतेन लिप्तः ये अन्ये स्वतः परिहृतात् अपि बिभ्यति स्म स्माय अवलोक लवदर्शित भावहारी भ्रूमण्डलप्रहितसौरतमन्त्रशौण्डैः पत्यः तु 16,000 अनङ्गबाणैः यस्य इन्द्रियं विमतितुं करणैः न विभव्यः बिभ्यव्यः तव अमृतकथा उदवहाः त्रिलोक्याः पादावनेज सरितः शमलानि हन्तुम् अनुश्रवं श्रुतिभिः अङ्घ्रिजम् अङ्गसङ्गैः तीर्थद्वयं शुचिशतः ते उपस्पृशन्ति बादरायणिरुवाच इति अभुष्टूय विबुधैः स ईशः शतधृतिः हरिम् अभ्यभाषत गोविन्दं प्रणय अम्बरम् आश्रितः ब्रह्मोवाच भूमेः भार अवताराय पुरा विज्ञापितः प्रभो त्वम् अस्माभिः अशेषात्मन् तथा एव उपपादितं धर्मश्च स्थापितः सत्सु सत्यसन्देषु वैत्वया कीर्तिश्च दिक्षु विक्षिप्ताः सर्वलोकमलापः अवतीर्य यदोहो वंशे बिभ्रद्रूपम् अनुत्तमं कर्माणि उद्धाम वृत्तानि हिताय जगतः अकृताः यानि ते चरितानि ईश मनुष्याः साधवः कलौ शृण्वन्तः कीर्तयन्तश्च तरिष्यन्ति अञ्जसातमः यद्वंशे अवतीर्णस्य भवतः पुरुषोत्तम शरत्शतं व्यतीयाय 25 प्रभो न अधुना ते अखिल आधार देवकार्य अवशेषितं कुलं च विप्रशापेन नष्टप्रायम् अभूतिदं ततः स्वधाम परमं विशस्व यदि मन्यसे स लोकान् लोकपालान् नः पाहि वैकुण्ठकिङ्करान्। श्री भगवान् उवाच अवधारितं ये तत्मे यदा आत विबुधेश्वर कृतं वः कार्यम् अखिलं भूमेः भारो अवतारितः तद् इदं यादवकुलं वीर्य शौर्य श्रिया उद्धतं लोकं जिगृक्षत रुद्धं मे वेलया इव महार्णवः यदि असंहृत्य दृप्तानां यदूनां विपुलं कुलं गन्तास्मि अनेन लोकः अयम् उद्वेलेन विनक्ष्यति इदानीं नाश आरब्धः कुलस्य द्विजशापतः यास्यामि भवनं ब्रह्मन् एतत् अन्ते तव अनग। श्रीशुकोवाच इत्युक्तः लोकनाथेन स्वयंभूः प्रणिपत्यतं सः देवगणैः देवः स्वधाम समपद्यत अतः तस्य महा उत्पातान्
द्वारवत्यां समुत्थितान् विलोक्य भगवानाह यदुवृद्धान् समागतान्। श्रीभगवानुवाच एते वै सुमहा उत्पाताः उत्तिष्ठन्ति इह सर्वतः। शापः च नः कुलस्य आसीत् ब्राह्मणेभ्यः दुरत्ययः। न वस्तव्यमिह अस्माभिः जिजीविषुभिः आर्यकाः। प्रभासं सुमहत्पुण्यं यास्यामः अद्य एव माचिरं। यत्र स्नात्वा दक्षशापात् गृहीतः यक्ष्मणा उडुराट् विमुक्तः किल्बिषात् सद्यः बेजे भूयः कलोदयम्। वयं च तस्मिन् आप्लुत्य तर्पयित्वा पितॄन् सुरान् भोजयित्वा उषिजः विप्रान् नानागुणवता अन्धसा। तेषु दानानि पात्रेषु श्रद्धया उक्त्वा महान्ति वै वृजिनानि तरिष्यामः दानैः नौभिः इव अर्णवम्। श्रीशुकौवाच एवं भगवता आदिष्टाः यादवाः कुलनन्दन गन्तुं कृतधियः तीर्थं स्यन्दनान् सम् अयुयुजन्। तन्निरीक्ष्य उद्धवः राजन् श्रुत्वा भगवता उदितं दृष्ट्वा अरिष्टानि घोराणि नित्यं कृष्णमनुव्रतः विविक्त उपसंगम्य जगत्याम् ईश्वरं प्रणम्य शिरसा पादौ प्राञ्जलिः तम् अभाषत। उद्धव उवाच देवदेवेश योगेश पुण्यश्रवणकीर्तन संहृत्य एतत् कुलं नूनं लोकं संत्यज्यते भवान्। विप्रशापं समर्थो अपि प्रत्यहन् यत् ईश्वरः न अहं तव अङ्घ्रिकमलं क्षणार्धम् अपि केशव त्यक्तुं समुत्सुकेनाथ स्वधाम नय मामपि। तव विक्रीडितं कृष्ण नृणां परममङ्गलं कर्णपीयूषमास्वाद्य त्यजति अन्यस्पृहां जनः। शय्या आसन अटन स्थान स्नान क्रीडा आशनादिषु कथं त्वां प्रियम् आत्मानं वयं भक्ताः त्यजेमहि। त्वया उपभुक्त स्रक् गन्धवासः अलङ्कार चर्चिताः उच्छिष्टभोजिनः दासाः तव मायां जयेमहि। वातरशनाः ये ऋषयः श्रमणाः ऊर्ध्वमन्तिनः ब्रह्माख्यं धाम ते यान्ति शान्ताः सन्यासिनः अमलाः। वयं तु इह महायोगिन् प्रमत्तः कर्मवर्त्मसु त्वद्वार्तया तरिष्यामः तावकैः दुस्तरं तमः स्मरन्तः कीर्तयन्तः ते कृतानि गदितानि च गति उत्स्मित ईक्षण श्वेली नृलोकविडम्बनं। श्रीशुकौवाच एवं विज्ञापितः राजन् भगवान् देवकीसुतः एकान्तिनं प्रियं नृत्यम् उद्धवं सम् अभाषत। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 6ोऽध्यायः। श्रीहरये नमः। अतः 7मोऽध्यायः। श्रीभगवानुवाच यदात मां महाभाग तच्चिकीर्षितमेव मे ब्रह्मा भवः लोकपालाः स्वर्वासं मे अभिकाङ्क्षिणः। मया निष्पादितं हि अत्र देवकार्यमशेषतः यदर्थमवतीर्णः अहम् अंशेन ब्रह्मणा अर्थितः। कुलं वैशापनिर्दग्धं नङ्क्ष्यति अन्योन्यविग्रहात् समुद्रः सप्तमे अहनि एतां पुरीं च प्लावयिष्यति। यर्हि एव अयं मया त्यक्तः लोको अयं नष्टमङ्गलः भविष्यति अचिरात् सातो कलिनामपि निराकृतः। न वस्तव्यं त्वया एव इह मया त्यक्ते महीतले। जनः अधर्मरुचिः भद्र भविष्यति कलौ युगे। त्वं तु सर्वं परित्यज्य स्नेहं स्वजनबन्धुषु मयि आवेश्य मनः सम्यक् समदृक् विचरस्वगां। यद् इदं मनसा वाचा चक्षुर्भ्यां श्रवणादिभिः नश्वरं गुह्यमानं च विद्धि मायामनोमयं। पुंसः अयुक्तस्य नाना अर्थभ्रमः स गुणदोषभाक् कर्म अकर्म विकर्म इति गुणदोषधियः बुधा। तस्माद्युक्ते इन्द्रियग्रामः युक्तचित्तः इदं जगत् आत्मनि ईक्षस्व विततम् आत्मानं मयि अधीश्वरे। ज्ञानविज्ञानसंयुक्तः आत्मभूतः शरीरिणाम् आत्मा अनुभवतुष्टात्मा न अन्तरायै विहन्यसे। दोषबुद्ध्या उभय अतीतः निषेधात् न निवर्तते। गुणबुद्ध्या च विहितं न करोति यथा अर्भकः। सर्वभूतसुहृशान्तः ज्ञानविज्ञाननिश्चयः पश्यन् मदात्मकं विश्वं न विपद्येत वै पुनः। श्रीशुकौवाच इति आदिष्टः भगवता महाभागवतः नृप। उद्धवः प्रणिपत्य आह तत्त्वविज्ञासुः
तत्त्वजिज्ञासुः अच्युतम् उद्धव उवाच योगेश योगविन्यास योगात्मन् योगसम्भव निःश्रेयसाय मे प्रोक्तः त्यागः संन्यासलक्षणः त्यागः अयं दुष्करः भूमन् कामानां विषयात्मभिः सुतरां त्वयि सर्वात्मन् अभक्तैः इति मे मतिः सोऽहं मम अहम् इति मूढमतिः विगाढः त्वन्मायया विरचित आत्मनि स अनुबन्धे तत्तु अञ्जसा निगदितं भवता यथा अहं संसादयामि भगवन् अनुषादिभृत्यं सत्यस्य ते स्वदृश आत्मनः अन्यं वक्तारमीश विबुधेषु अपि न अनुचक्षे सर्वे विमोहितधियः तव मायया इमे ब्रह्मादयः तनुभृतः बहिरर्थभावाः तस्माद्भवन्तम् अनवद्यम् अनन्तपारं सर्वज्ञम् ईश्वरम् अकुण्ठविकुण्ठधिष्ण्यं निर्विण्णदीः अहमूह वृजिन अभितप्तः नारायणं नरसकं शरणं प्रपद्ये श्रीभगवानुवाच प्रायेण मनुजा लोके लोकतत्त्वविचक्षणाः समुद्धरन्ति हि आत्मानम् आत्मना एव अशुभ आशयात् आत्मनः गुरुः आत्मा एव पुरुषस्य विशेषतः यत्प्रत्यक्ष अनुमानाभ्यां श्रेयः असौ अनुविन्दते पुरुषत्वे च मां धीराः साङ्ख्ययोगविशारदाः आविस्तरां प्रपश्यन्ति सर्वशक्ति उपबृंहितम् एक द्वि त्रि चतुष्पादः बहुपादः तथा अपदः बह्व्यः सन्ति पुरः सृष्टाः तासां मे पौरुषी प्रिया अत्र मां मार्गयन्ति अद्धा युक्ताः हेतुभिः ईश्वरं गृह्यमाणैः गुणैः लिङ्गैः अग्राह्यम् अनुमानतः अत्रापि उदाहरन्ति मिमम् इतिहासं पुरातनम् अवधूतस्य संवादं यदोः अमिततेजसः अवधूतं द्विजं कञ्चित् चरन्तम् अकुतोभयं कविं निरीक्ष्य तरुणं यदुः पप्रच्छ धर्मवित् यदुर्वाच कुतः बुद्धिः इयं ब्रह्मन् अकर्तुः सुविशारदा याम् आसाद्य भवान् लोकं विद्वंश्चरति बालवत् प्रायः धर्मार्थकामेषु विवित्सायां च मानवाः हेतुना एव समईहन्ते आयुषः यशसः श्रियः त्वं तु कल्पः कविः दक्षः सुभगः अमृतभाषणः न कर्ता न ईहसे किञ्चित् जड उन्मत्त पिशाचवत् जनेषु दह्यमानेषु कामलोभ दावाग्निना न तप्यसे अग्निना मुक्तः गंगाम्बस्थ इव दीपः त्वं हीनः पृच्छतां ब्रह्मन् आत्मनि आनन्दकारणं ब्रूहि स्पर्शविहीनस्य भवतः केवलात्मनः श्रीभगवानुवाच यदुना एव महाभागः ब्रह्मण्येन सुमेधसा पृष्ठः स भाजितः प्राह प्रश्रय अवनतं द्विजः ब्राह्मण उवाच सन्ति मे गुरवः राजन् बहवः बुद्धि उपाश्रिताः यतः बुद्धिम् उपादाय मुक्तः अटामि इह तान् शृणु पृथिवी वायुः आकाशम् आपः अग्निः चन्द्रमा रविः कपोतः अजगरः सिन्धुः पतङ्गः मधुकृत् गजः मधुः हरिणः मीनः पिङ्गला कुररः अर्भकः कुमारी शरकृत् सर्पः ऊर्णनाभिः सुपेशकृत् एते मे गुरवः राजन् चतुर्विंशति आश्रिताः शिक्षावृत्तिभिः एतेषाम् अशिक्षम् इह आत्मनः यतः यद् अनुशिक्षामि यथा वा नाहुष आत्मज तदा पुरुषव्याघ्र निबोध कथयामि ते भूतैः आक्रम्यमाणो अपि धीरः दैववशानुगैः तद्विद्वान् न चलेत् मार्गात् अन्वशिक्षन् चितेः व्रतं शाश्वतपरार्थ सर्वैकः परार्थ एकांत संभवः साधुः शिक्षेत भूभृत्तः नग शिष्यः परात्मतां प्राणवृत्त्या एव सन्तुष्येत मुनिः नैव इन्द्रियप्रियैः ज्ञानं यथा न नश्येत न अवकीर्येत वाङ्मनः विषयेषु आविशन् योगी नाना धर्मेषु सर्वतः गुणदोष व्यपेतात्मा न विसज्जेत वायुवत् पार्थिवेषु इह देहेषु प्रविष्टः तद्गुण आश्रयः गुणैः न युज्यते योगी गन्धैः वायुरिव आत्मदृक्
अन्तर्हितश्च स्थिरजङ्गमेषु ब्रह्मात्मभावेन अन्वयेन व्याप्तया अव्यवच्छेदम् असङ्गम् आत्मनः मुनिः नभस्त्वं विततस्य भावयेत् तेजो अप अन्नमयैः भावैः मेघाद्यैः वायुना ईरितैः न स्पृश्यते नभः तद्वत् कालसृष्टैः गुणैः पुमान् स्वच्छः प्रकृतितः स्निग्धः माधुर्यः तीर्थभूः नृणां मुनिः पुनाति अपां मित्रं ईच्छा उपस्पर्शकीर्तनैः तेजस्वी तपसा दीप्तः दुर्दर्श उदरभाजनः सर्वभक्षः अपि युक्तात्मा न आदत्ते मलम् अग्निवत् क्वचित् छन्नः क्वचित् स्पष्टः उपास्यः श्रेय इच्छतां भुङ्क्ते सर्वत्र धातॄणां दहन् प्राग् उत्तर अशुभम् स्वमायया सृष्टिम् इदं सदसत् लक्षणं विभुः प्रविष्टः ईयते तत्तत् स्वरूपः अग्निरिव एदसि विसर्गाद्याः श्मशानान्ताः भावाः देहस्य न आत्मनः कलानामिव चन्द्रस्य कालेन अव्यक्त वर्त्मना कालेन हि ओगवेगेन भूतानां प्रभव अप्ययौ नित्यौ अपि न दृश्येते आत्मनः अग्नेः यथा अर्चिषां गुणैः गुणान् उपादत्ते यथा कालं विमुञ्चति न तेषु युज्येत योगी गोभिः गाः इव गोपतिः बुध्यते स्वेन भेदेन व्यक्तिस्थ इव तद्गतः लक्ष्यते स्थूलमतिभिः आत्मा च अवस्थितः अर्कवत् न अतिस्नेहः प्रसङ्गः वा कर्तव्यः क्वापि केनचित् कुर्वन् विन्देत सन्तापं कपोत इव दीनदीः कपोतः कश्चन अरण्ये कृतनीडः वनस्पतौ कपोत्या भार्यया सार्धम् उवास कतिचित्मसमाः कपोतौ स्नेहगुणितहृदयौ गृहधर्मिणौ दृष्टि अङ्गम् अङ्गेन बुद्धिं बुद्धया बबन्धतुः शय्या आसन अटन स्थान वार्ता क्रीडा अशनादिकं मिथुनुभूय विस्रब्धौ चेरतुः वनराजिषु यं वाञ्छति सा राजन् तर्पयन्ति अनुकम्पिता तं सम् अनयत्कामं कृष्णेन अपि अजितेन्द्रियः कपोति प्रथमं गर्भं गृह्णन्ति काले आगते अंडानि सुषुवे नीडे स्वपत्युः सन्निधौ सति तेषु काले व्यजायन्ते रचित अवयवाः हरेः शक्तिभिः दुर्विभाव्याभिः कोमल अङ्गतनूरुहाः प्रजाः पुपुषतुः प्रीतौ दंपति पुत्रवत्सलौ शृण्वन्तौ कूजितं तासां निर्वृत्तौ कलभाषितैः तासां पतत्रैः सुस्पर्शैः कूजितैः मुग्धचेष्टितैः प्रत्युद्गमैः अदीनानां पितरौ मुदम् आपतुः स्नेह अनुबन्ध हृदयौ अन्योन्यं विष्णुमायया विमोहितौ दीनधियौ शिशून् पुपुषतुः प्रजाः एकदा जग्मतुः तासाम् अन्नार्थं तौ कुटुम्बिनौ परितः कानने तस्मिन् अर्तिनौ चेरतुः चिरं दृष्ट्वा तान् लुब्धकः कश्चित् यदृच्छातः वनेचरः जगृहे जालमातत्य चरतः स्व आलय अन्तिके कपोतश्च कपोती च प्रजा पोषे सदा उत्सुकौ गतौ पोषणम् आदाय स्वनीडम् उपजग्मतुः कपोति स्व आत्मजान् वीक्ष्य बालकान् जालसंवृतान् तान् अभ्यधावत् क्रोशन्ति क्रोशतः वृषदुःखिता सा असकृत स्नेहगुणिता दीनचित्ता अजमायया स्वयं च आबध्यत शिचा बद्धान् पश्यन्ति अपस्मृतिः कपोतश्च आत्मजान् बद्धान् आत्मनो अपि अधिकान् प्रियान् भार्यां च आत्मसमां दीनः विललाप अति दुःखितः अहो मे पश्यत अपायम् अल्पपुण्यस्य दुर्मतेः अतृप्तस्य अकृत अर्थस्य गृहः
त्रैवर्गिकः हतः अनुरूपा अनुकूला च यस्य मे पति देवता शून्ये गृहे मां संत्यज्य पुत्रैः स्वर्याति साधुभिः सो अहं शून्ये गृहे दीनः मृतदारः मृतप्रजः जिजीविषे किमर्थं वा विदुरः दुःखजीवितः तां सता एव आवृतान् शिग्भिः मृत्युग्रस्तान् विचेष्टतः स्वयं च कृपणः शिक्षु पश्यन्नपि अबुधः अपतत् तं लब्ध्वा लुब्धकः क्रूरः कपोतं गृहमेदिनं कपोतकान् कपोतींश्च सिद्धार्थः प्राययौ गृहम् एवं कुटुम्बी अशान्त आत्मा द्वन्द्वारामः पतत्रिवत् पुष्णन् कुटुम्बं कृपणः स अनुबन्धः अवसीदति यः प्राप्य मानुषं लोकं मुक्तिद्वारम् अपावृतं गृहेषु कगवत् सक्तः तम आरूढच्युतं विदुः इति श्रीमद्भागवते महापुराणे पारमहंस संहितायाम् 11 स्कन्धे 7मोऽध्यायः। श्रीहरये नमः। अथ 8मोऽध्यायः। ब्राह्मण उवाच सुखम् ऐन्द्रियकं राजन् स्वर्गे नरके एव च देहिनां यत् यथा दुःखं तस्मात् न इच्छेत तद्बुधः ग्रासं सुमृष्टं वीरसं महान्तं स्तोकमेव च वा यदृच्छया एव आपतितं ग्रसेत अजगरः अक्रियः शयीत अहानि भूरीणि निराहारः अनुपक्रमः यदि न उपनमेत ग्रासः महा अहिरिव दिष्टबुक् ओजस्सहो बलयुतं बिभ्रद्देहम् अकर्मकं शयानः वीतनिद्रश्च न ईहेत इन्द्रियवानपि मुनिः प्रसन्नगम्भीरः दुर्विगाह्यः दुरत्ययः अनन्तपारः हि अक्षोभ्यः स्तिमित उद इव अर्णवः समृद्धकामः हीनो वा नारायणपरो मुनिः न उत्सर्पेत न शुष्येत सरिद्भिः इव सागरः दृष्ट्वा स्त्रियं देवमायां तद्भावैः अजितेन्द्रियः प्रलोभितः पतति अन्धे तमसि अग्नौ पतङ्गवत् योषित हिरण्य आभरण अम्बरादि द्रव्येषु मायारचितेषु मूढः प्रलोभितात्मा हि उपभोगबुद्ध्या पतङ्गवत् नश्यति नष्टदृष्टिः स्तोकं ग्रसेद्ग्रासं देहः वर्तते यावता गृहान् अहिंसान् आतिष्ठेत वृत्तिं माधुकरी मुनिः अणुभ्यश्च महद्भ्यश्च शास्त्रेभ्यः कुशलः नरः सर्वतः सारमादद्यात् पुष्पेभ्य इव षट्पदः सायन्तनं श्वस्तनं वा न सङ्गृह्णीत भिक्षितं पाणिपात्र उदराम् अत्र मक्षिका इव न सङ्ग्रही सायन्तनं श्वस्तनं वा न सङ्गृह्णीत भिक्षुकः मक्षिका इव सङ्गृह्णन् सः तेन विनश्यति कदापि युवतीं भिक्षुः न स्पृशेत दारवीमपि स्पृशन् करी इव बध्येत करिण्या अङ्गसङ्गतः न अधिगच्छेत स्त्रियं प्राज्ञः कर्हिचित् मृत्युम् आत्मनः बल अधिकैः सह हन्येत गजैः अन्यैः गजः यथा न देयं न उपभोग्यं च लुब्धैः यद् दुःखसञ्चितं भुङ्क्ते तदपि तच्च अन्यः मधुः इव अर्थवित्त मधु सुदुःख उपार्जितैः वित्तैः आशासानां गृहाशिषः मधुः इव अग्रतो भुङ्क्ते यतिः वै ग्रहमेदिनां ग्राम्यगीतं च न शृणुयात् यतिः वनचरः क्वचित् शिक्षेत हरिण्यात् बद्धात् मृग्योः गीतमोहितात् नृत्यवादित्रगीतानि जुषन् ग्राम्याणि योषिताम् आसां क्रीडनकः वश्यः ऋष्यशृङ्गः मृगीसुतः जिह्वया अति प्रमाथिन्या जनः रसविमोहितः मृत्युं रुच्छति असद्बुद्धिः मीनः तु बडिशैः यथा इन्द्रियाणि जयन्ति आशु निराहाराः मनीषिणः वर्जयित्वा तु रसनं तत् अन्नस्य वर्धते तावज्जितेन्द्रियः न स्यात् विजितानि इन्द्रियः पुमान् न जयेत् रसनं यावत्
जितं सर्वं जिते रसे पिङ्गळानां वेश्या आसीत् विदेहनगरे पुरा तस्यामे शिक्षितं किञ्चित् निबोध नृपनन्दन सा स्वैरिणी एकदा कान्तं सङ्केत उपनेष्यति अभूतकाले बहिः द्वारि बिभ्रति रूपम् उत्तमं मार्गे आगच्छतः वीक्ष्य पुरुषान् पुरुषऋषभ तान् शुल्कदान् वित्तवतः कान्तान् मेने अर्थकामुका आगतेषु अपयातेषु सा सङ्केत उपजीविनी अपि अन्यः वित्तवान् कोऽपि माम् उपैष्यति भूरिदः एवं दुराशया ध्वस्त निद्रा द्वारि अवलम्बति निर्गच्छन्ति प्रविशति निशीतं सम् अपद्यत तस्या वित्ताशया शुष्यत् वक्त्रायाः दीनचेतसः निर्वेदः परमः जज्ञे चिन्ताहेतुः सुखावहः तस्या निर्विण्णचित्तायाः गीतं शृणु यथा मम निर्वेद आशापाशानां पुरुषस्य यथा हि असिः न हि अंगात् जात निर्वेदः देहबन्धं जिहासति यथा विज्ञानरहितः मनुजः ममतां नृप पिङ्गळा उवाच अहो मे मोहविततिं पश्यत अविजित आत्मनः या कान्तात् असतः कामं कामये येन बालिशा सन्तं समीपे रमणं रतिप्रदं वित्तप्रदं नित्यम् इमं विहाय अकामदं दुःखभय अधिशोक मोहप्रदं तुच्छम् अहं भजे अज्ञा अहो मया आत्मा परितापितः वृथा साङ्केतवृत्त्या अतिविगर्ह्य वार्तया स्त्रैणात् नरात् या अर्थतृषः अनुशोच्यात् क्रीतेन वित्तं रतिम् आत्मना इच्छति यद् अस्तिभिः निर्मित वंशवंश्यः स्थूणं त्वचा रोमनकैः पिनद्धं क्षरन् नवद्वारम् अघारमेतद् विड्मूत्रपूर्ण मद् उपैति का अन्या विदेहानां पुरेहि अस्मिन् अहम् एका एव मूढधीः यान् यम् इच्छन्ति असति अस्मात् आत्मदात् कामम् अच्युतात् सुहृत् प्रेष्ठतमः न अथ आत्मा च अयं शरीरिणां तं विक्रीय आत्मना एव अहं रेमे अनेन यथा रमा कियत् प्रियं ते व्यभजन् कामाः ये कामदा नराः आद्यन्तवन्तः भार्यया देवा वा कालविद्रुताः नूनं भगवान् प्रीतः विष्णुः केनापि कर्मणा निर्वेदो अयं दुराशायाः यन्मे जातः सुखावहः मा एवं स्युःमन्तभाग्यायाः क्लेशाः निर्वेदहेतवः येन अनुबन्धं निर्हृत्य पुरुषः शमं ऋच्छति तेन अपकृतम् आधाय शिरसा ग्राम्य संगताः त्यक्त्वा दुराशाः शरणं व्रजामि तम् अधीश्वरं सन्तुष्टा श्रद्धति एतद् यथा लाभेन जीवति विहरामि अमुना एव अहम् आत्मना रमणेन वै संसारकूपे पतितं विषयैः मुषित ईक्षणं ग्रस्तं काल अहिना आत्मानं को अन्यः त्रातुम् अधीश्वरः आत्मा एव हि आत्मनः गोप्ता निर्विद्येत यदा अखिलात् अप्रमत्त इदं पश्येत् ग्रस्तं काल अहिना जगत् ब्राह्मण उवाच एवं विवसितं मतिः दुराशां कान्ततर्षजां चित्वा उपशमम् आस्थाय शय्याम् उपविवेश सा आशाये परमं दुःखं नैराश्यं परमं सुखं यथा संच्छिद्य कान्त आशां सुखं शुश्वाप पिङ्गला इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 8मोऽध्यायः श्रीहरये नमः। अथ 9मोऽध्यायः ब्राह्मण उवाच परिग्रहः हि दुःखाय यद्यत् प्रियतमं नृणाम् अनन्तं सुखमाप्नोति तद्विद्वान् यः तु अकिञ्चनः स अमिषं कुररं जग्नुः बलिनः ये निरामिषाः तद् आमिषं परित्यज्य स सुखं सम् अविन्दत न मे मान अवमानोस्तः न चिन्ता गेहपुत्रिणाम् आत्मक्रीडा आत्मरतिः विचरामि इह बालवत् द्वव्येव चिन्तया मुक्तौ परमानन्द आप्लुतौ यो विमुग्धः जडः बालः
यो गुणेभ्यः परं गतः क्वचित् कुमारी तु आत्मानं वृणानान् गृहमागतान् स्वयं तान् अर्हयामास क्व अपि यातेषु बन्धुषु तेषाम् अव्यवहारार्थं शालीन् रहसि पार्थिव अवग्नन्त्याः प्रकोष्ठस्थाः चक्रुः शङ्काः स्वनं महत् सा तज्जुगुप्सितं मत्वा महती व्रीडिता ततः भवञ्ज एकशः शङ्कान् द्वौ पाणयोः अशेषयत् उभयोः अपि अभूत् घोषः हि अवग्नन्त्याः स्म शङ्कयोः तत्रापि एकं निरविदत् एकस्मात् न अभवत् ध्वनिः अन्वशिक्षम् अहं तस्याः उपदेशम् अरिन्दम लोकान् अनुचरन् एतान् लोकतत्त्वविवित्सया वासे बहूनां कलहः भवेत् वार्ताद्वयोः अपि एक एव चरे तस्मात् कुमार्याः इव कङ्कणः मन एकत्र संयुज्यात् जितश्वासः जितासनः वैराग्य अभ्यासयोगेन ध्रियमाणम् अतन्द्रितः यस्मिन् मनः लब्धपदं यद् एतत् शनैः मुञ्चति कर्मरेणोन् सत्त्वेन वृद्धेन रजस्तमश्च विधूय निर्वाणम् उपैति अनिन्दनं तदैव आत्मने अवरुद्धचित्तः न वेद किञ्चित् बहिरन्तरं वा यथा इषुकारः नृपतिं व्रजन्तं इषौ गतात्मा न ददश पार्श्वे एकचारी अनिकेतः स्यादप्रमत्तः गुहाशयः अलक्षमाण आचारैः मुनिः एकः अल्पभाषणः गृह आरम्भः अधिदुःखाय विफलश्च अध्रुव आत्मनः सर्पः परिकृतं वेश्म प्रविश्य सुखम् एदते परकृतं वेश्म प्रविश्य सुखमेदते एकः नारायणः देवः पूर्वसृष्टं स्वमायया संहृत्य कालकलया कल्पान्ते इदम् ईश्वरः एक एव अद्वितीयः अभूत् आत्मा आधारः अखिल आश्रयः कालेन आत्मा अनुभावेन साम्यं नीतासु शक्तिषु सत्त्वादिषु आदिपुरुषः प्रधानपुरुषेश्वरः पर अवराणां परमः आस्ते कैवल्यसंज्ञितः केवल अनुभव आनन्द सन्दोहः निरुपाधिकः केवल आत्मानुभावेन स्वमायां त्रिगुणात्मिकां संक्षोभयन् सृजति आदौ तया सूत्रम् अरिन्दम तम् आहुः त्रिगुणव्यक्तिं सृजन्तीं विश्वतो मुखं यस्मिन् प्रोतम् इदं विश्वं येन संसरते पुमान् यथा ऊर्णनाभिः हृदयात् ऊर्णां सन्तत्य वक्त्रतः तया विहृत्य भूयः तां ग्रसति एवं महेश्वरः यत्र यत्र मनोदेहि धारयेत् सकलं दिया स्नेहात् द्वेषात् भयात् वापि याति तत्तत्स्वरूपतां कीटः पेशस्कृतं ध्यायन् कुड्यान्तेन प्रवेशितः याति तत्सात्मतां राजन् पूर्वरूपम् असन्त्यजन् एवं गुरुभ्यः एतेभ्यः एषा मे शिक्षिता मतिः स्वात्म उपशिक्षितां बुद्धिं शृणु मे वदतः प्रभो देहो गुरुः मम विरक्तिविविक्तहेतुः बिभ्रत्स्म सत्त्वनिधनं सतत आर्ति उदर्कम् तत्त्वानि अनेन विमृशामि यथा तथापि पारख्यं यदि अवसितः विचरामि असङ्गः जाया आत्मज अर्थ पशु भृत्य गृह आप्तवर्गान् पुष्णाति यत्प्रियचिकीर्षुतया वितन्वन् स्व अन्ते सकृश्रम् अवरुद्धधनः देहः सृष्ट्वा अस्य बीजम् अवसीदति वृक्षधर्मा जिह्वा एकतः अमुम् उपकर्षति कर्हि तर्षा शिष्णः अन्यतः त्वक् उदरं श्रवणं कुतश्चित् घ्राणः अन्यतः चपलदृक् क्व च कर्मशक्तिः बह्व्यः सपत्न्यः इव गेकपतिं लुनन्ति सृष्ट्वा पुराणि विविधानि अजया आत्मशक्त्या वृक्षान् सरीसृप पशून् खग दंश मत्स्यान् तैः अतुष्टहृदयः पुरुषं विदाय ब्रह्म अवलोकदिशनं मुदम् आप देवः लब्ध्वा सुदुर्लभम् इदं बहुसम्भवान्ते मानुष्यम् अर्थदम् अनित्यम् अपि इह धीरः तूर्णं यतेन न पतेत् अनुमृत्युद यावत् निःश्रेयसाय विषयः खलु सर्वतः स्यात्
एवं सञ्जातवैराग्यः विज्ञान अलोक आत्मनि विचरामि महीं येता मुक्तसङ्गः अनहङ्कृतिः न हि एकस्मात् गुरोः ज्ञानं सुस्थिरं स्यात् सुपुष्कलं ब्रह्मो तद् अद्वितीयं वै गीयते बहुधा ऋषिभिः श्रीभगवानुवाच इत्युक्त्वा स यदुं विप्रः तम् आमन्त्र्य गभीरधीः वन्दितः अभ्यर्थितः राज्ञा ययौ प्रीतः यथा आगतम् अवधूतवचः श्रुत्वा पूर्वेषां नः स पूर्वजः सर्वसङ्गविनिर्मुक्तः समचित्तः बभूवः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 9मोऽध्यायः। श्रीहरये नमः। अथ 10मोऽध्यायः। श्रीभगवानुवाच मया उदितेषु अवहितः स्वधर्मेषु मदाश्रयः वर्णाश्रमकुल आचारम् अकामात्मा सम् आचरेत् अन्वीक्षेत विशुद्धात्मा देहिनां विषयात्मनां गुणेषु तत्त्वध्यानेन सर्व आरम्भ विपर्ययं सुप्तस्य विषय अलोकः ध्यायतः वा मनोरथः नाना आत्मकत्वात् विफलः तथा वेदात्मदीः गुणैः निवृत्तं कर्म सेवेत प्रवृत्तं मत्परः त्यजेत् जिज्ञासायां संप्रवृत्तः न आद्रियेत् कर्मचोदनां यमान् अभीक्ष्णं सेवेत नियमान् मत्परः क्वचित् मद अभिज्ञं गुरुं शान्तम् उपासीत मदात्मकम् अमानि अमत्सरः दक्षः निर्ममः दृढसौहृदः असत्वरः अर्थजिज्ञासुः अनसूयुः अमोघवाक् जाया अपत्य गृहक्षेत्र स्वजन द्रविणादिषु उदासीनः समं पश्यन् सर्वेषु अर्थमिव आत्मनः विलक्षणः स्थूलसूक्ष्मात् देहात् आत्मा ईक्षिता स्वदृक् यथा अग्निः दारुणः दाह्यात् दाहकः अन्यः प्रकाशकः निरोध उत्पत्ति अणुबृहत् नानात्वं तत्कृतान् गुणान् अन्तःप्रविष्टः आदत्त एवं देहगुणान् परः यो असौ गुणैः विरचितः देहो अयं पुरुषस्य हि संसारः तन्निबोध अयं पुंसः विद्यात् चिदात्मनः तस्मात् जिज्ञासया आत्मानम् आत्मस्थं केवलं परं संगम्य निरसेत् एतद् वस्तु बुद्धिं यथाक्रमम् आचार्यः अरणिः आद्यः स्यात् अन्ते वासी उत्तर अरणिः तत्सन्धानं प्रवचनं विद्यासन्धिः सुखावहः वैशारदी स अतिविशुद्धबुद्धिः दुनोति मायां गुणसम्प्रसूतां गुणांश्च सन्दह्य यदात्मम् एतत् स्वयं च शाम्यति असमिद् यथा अग्निः अथ येषां कर्मकर्तॄणां भोक्तॄणां सुखदुःखयोः नानात्वम् अथ नित्यत्वं लोककाल आगम आत्मनां मन्यसे सर्वभावानां संस्थाहि औत्पत्तिः यथा तत्तद् आकृतिभेदेन जायते भिद्यते च दीः एवमपि अङ्ग सर्वेषां देहिनां देहयोगतः काल अवयवतः सन्ति भावाः जन्मादयः असकृत् अत्रापि कर्मणां कर्तुः अस्वातन्त्र्यं च लक्ष्यते भोक्तुश्च सुखयोः को नु अर्थः विवशं भजेत न देहिनां सुखं किञ्चित् विद्यते विदुषामपि तथा च दुःखं मूढानां वृथा अहङ्करणं परं यदि प्राप्तिं विघातं च जानन्ति सुखदुःखयोः ते अपि अद्धा न विदुः योगं मृत्युः न प्रभवेत् यथा को नु अर्थः सुखयति येनं कामः वा मृत्युः अन्तिके आघातं नीयमानस्य वद्यस्य इव न तुष्टितः श्रुतं च दृष्टवत् तुष्टं स्पर्धा असूया अध्यय व्ययैः बहु अंतराय कामत्वात् कृषिवत् चापि निष्फलम् अंतरायैः अवहितः
यदि धर्मः सु अनुष्ठितः तेन अपि निर्जितं स्थानं यथा गच्छति तत् शृणु। इष्ट्वा इह देवताः यज्ञैः स्वर्लोकं याति याज्ञिकः भुञ्जीत देववत् तत्र भोगान् दिव्यान् निज अर्जितान् स्वपुण्य उपचिते शुभ्रे विमाने उपगीयते गन्धर्वैः विहरन् मध्ये देवीनां हृद्यवेशदृक् स्त्रीभिः कामगयानेन किङ्किणी जालमालिना क्रीडन् वेद आत्मपातं सुर आक्रीडेषु निर्वृतः तावत् प्रमोदते स्वर्गे यावत् पुण्यं समाप्यते क्षीणपुण्य पतति अर्वाक् अनिच्छन् कालचालितः यदि अधर्मरतः संगात् असतां वा अजितेन्द्रियः कामात्मा कृपणः लुब्धः स्त्रैणः भूतविहंसकः पशून् अविधिना आलभ्य प्रेतभूतगणान् यजन् नरकान् अवशः जन्तुः गत्वा याति उल्बणं तमः कर्माणि दुःख उदर्काणि कुर्वन् देहेन तैः पुनः देहम् आभजते तत्र किं सुखं मर्त्यधर्मिणः लोकानां लोकपालानां मद्वयं कल्पजीविनां ब्रह्मणो अपि भयं मत्तः द्विपरार्धपरायुषः गुणाः सृजन्ति कर्माणि गुणः अनुसृजते गुणान् जीवः तो गुणसंयुक्तः भुङ्क्ते कर्मफलानि असौ यावत् स्यात् गुणवैषम्यं तावत् नानात्वमात्मनः नानात्वम् आत्मनः यावत् पारतन्त्र्यं तदैव हि यावद् अस्य अस्वतन्त्रत्वं तावद् ईश्वरतः भयं य एतत् सम् उपासीरन् ते मुह्यन्ति शुचार्पिताः काल आत्मा आगमः लोकः स्वभावः धर्म एव च इति मां बहुधा प्राहुः गुणव्यतिकरे सति उद्धव उवाच गुणेषु वर्तमानो अपि देहजेषु अनपावृतः गुणैः न बध्यते देहि बध्यते वा कथं विभो कथं वर्तेत विकरेत कैः वा न्यायेत लक्षणैः किं भुञ्जीत उद विसृजेत शयीत आसीत याति वा एतत् अच्युत मे ब्रूहि प्रश्नविदाम्बर नित्यमुक्तः नित्यबद्धः एक एव इति मे भ्रमः। इति श्रीमद्भागवते महापुराणे पारमहंससंहितायाम् एकादशस्कन्धे भगवद् उद्धव संवादे दशमोऽध्यायः। श्रीहरये नमः।